ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरप्रकरणं पठन्तः स्मः। तत्रापि फिटसूत्राणां विषये अस्माभिः पठ्यमानं वर्तते। फिटसूत्रप्रकरणस्य अस्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे सर्वादौ अस्माभिः यत् सूत्रं पठितं तत् स्वाङ्गाख्यायामादिर्वा इति। तत्र स्वाङ्गाख्यायां यः आदिः भवति तस्य विकल्पेन उदात्तत्वं भवति इत्युक्तम्। इह दक्षिणस्याद्यन्तौ पर्यायेण उदात्तौ स्तः दक्षिणशब्दस्य अनुवृत्तिः भवति। दक्षिणो बाहुः आख्याग्रहणं किं प्रत्यङ्मुखस्य आसीनस्य वामपाणिर्दक्षिणो भवति। तादृशस्य दक्षिणस्य प्रकृते स्वरविधानं नास्ति इति पठितं। ततः छन्दसि च इति अग्रिमं सूत्रं पठितम्। अस्वाङ्गार्थमिदं दक्षिणः तत्र उक्तम्। इह पर्यायेण आद्यन्तौ उदात्तौ भवतः दक्षिणः इति पठितं। तदनन्तरं कृष्णस्य मृगाख्या चेत् अमृगाख्या यदि भवति तदा कृष्णशब्दस्य अन्तः उदात्तः भवति। वर्णानां तणेत्याद्युदात्तत्वे प्राप्ते अन्तोदात्तो विधीयते। कृष्णानां व्रीहीणां कृष्णो नो नाव वृषभः मृगाख्यायां तु कृष्णो रात्र्यै इति दलकृत्यमपि दृष्टं। ततः अग्रिमं सूत्रं पठितं वा नामधेयस्य इति। कृष्णस्य इत्येव नाम कृष्णशब्दः नामधेयत्वेन यदि प्रयुज्यते तर्हि विकल्पेन तत्र अन्तोदात्तता भवति इति। अयं वाङ् कृष्णो अश्विना कृष्णः ऋषिः इति उदाहरणद्वयं तत्र दृष्टं। नाम स्थलद्वये कृष्णशब्दस्य तत्र स्वरविधानं दृष्टं। ततः तत्र अग्रिमं सूत्रं पठितं शुक्लगौरयोरादिः इति। तत्र शुक्ल अपि च गौर इत्यनयोः शब्दयोः आद्यः अच् उदात्तः भवति। नित्यमुदात्तः स्यादित्येके वा इत्यनुवर्तते इति तु युक्तं। सरो गौरो यथापि वा इत्यत्र अन्तोदात्तदर्शनात् इत्युक्तं। विकल्पः एव प्रकृते वरः इति। ततः अग्रिमं सूत्रं पठितम् अङ्गुष्ठोदकबकवशानां छन्दस्यन्तः इति। अङ्गुष्ठस्य स्वाङ्गानाम् अकुर्वादीनामिति द्वितीयस्य उदात्तत्वे प्राप्ते अन्तोदात्तार्थः अयमारम्भः। वशाग्रहणं नियमार्थं छन्दस्येवेति तेन लोके आद्युदात्तता इत्याहुः। अग्रिमं सूत्रं पृष्ठस्य च इति पठितं। छन्दस्यन्तः उदात्तः स्याद्वा पृष्ठशब्दस्य भाषायां पृष्ठम् इति। ततः अग्रिमं सूत्रं पठितम् अर्जुनस्य तृणाख्या चेत् उनर्वन्नन्तानामिति आद्युदात्तस्य अपवादः अयं भवति। नाम तृणाख्या यदि अस्ति तदा एव अत्र अन्तोदात्तता भवति इति अर्थः पठितः। ततः अर्यस्य स्वाम्याख्या चेत् नाम अर्यशब्दस्य स्वाम्याख्या यदि भवति तदा एव तत्र अन्तोदात्तता भवति इति भावः। यान्तस्य अन्त्यात् पूर्वमिति यतो नावः इति वाद्युदात्ते प्राप्ते इदं वचनं भवति इति उक्तम्। ततः सूत्रं पठितम् आशाया अधिकाख्या चेत् तत्र दिगाख्या यदि न भवति तदा आशा इति शब्दस्य अन्तोदात्तता भवति। दिगाख्या व्यावृत्त्यर्थमिदम् इत्युक्तम्। अतएव ज्ञापकात् दिक्पर्यायस्य आद्युदात्तता इन्द्र आशाभ्यस्परी इति पठितः प्रयोगः। ततः नक्षत्राणामाब्विषयाणाम् इति तत्र अस्माभिः पठितं। तत्र अन्तः उदात्तः स्यात्
आश्लेषानुराधादीनां लघावन्ते इति प्राप्ते ज्येष्ठाशपिष्ठादिनिष्ठा निष्ठानाम् इष्ठन्नन्तत्वेन आद्युदात्तत्वे प्राप्ते इदं वचनं भवति इति तत्र उक्तं। ततः न कुपूर्वस्य कृत्तिकाख्या चेत् इति अग्रिमं सूत्रं पठितम्। अन्तः उदात्तः न इति तत्र उक्तं। कृत्तिका नक्षत्रं नाम कीदृशस्य कुपूर्वस्य। केचित्तु कुपूर्वः यः आप् तद्विषयाणामिति व्याख्याय आर्यिका बहुलिका इत्यत्राप्यन्तोदात्तो न इत्याहुः इति कथयन्ति। ततः सूत्रं पठितं घृतादीनां च घृतादिगणे पठितानां शब्दानाम् अन्तोदात्तता भवति। घृतं मिमीक्षे आकृतिगणोऽयं। ततः पठितं ज्येष्ठकनिष्ठयोर्वयसि इति अन्तः उदात्तो भवति इत्युक्तं। तत्र वयस्यर्थे गम्यमाने ज्येष्ठशब्दस्य कनिष्ठशब्दस्य च अन्तोदात्तता भवति। ज्येष्ठ आह चमसा कनिष्ठ आह चतुरः वयसि किं ज्येष्ठः श्रेष्ठः कनिष्ठोल्पिष्ठः अत्र नीत्वा इह नीत्वादाद्युदात्तः एव इत्युक्तम्। ततः अग्रिमं सूत्रं पठितं बिल्वतिष्ययोः स्वरितो वा इति। तत्र बिल्वशब्दस्य तिष्यशब्दस्य च विकल्पेन स्वरितत्वं भवति। पक्षे उदात्तः बिल्वः तिष्यः इति प्रथमः पादः अत्र समाप्तिं गतः। ततः द्वितीयस्य पादस्यापि तत्र आरम्भः कृतः। तत्र अधिकारसूत्रं पठितम्। अथादिः प्राक् शकटेः नाम अधिकारोऽयं शकटिशकट्योरिति यावत् एतत् सूत्रं यावत् तत्र नाम आदिः स्वरः उदात्तः भवति इति अयम् अधिकारः पठितः। भिषोऽन्त उदात्त इत्यतः भिषः अन्तः इति तु भिषः उदात्तः इति अनयोः तु अनुवर्तनं तत्र भवत्येव। ततः सूत्रं पठितं ह्रस्वान्तस्य स्त्रीविषयस्य। ह्रस्वान्तः शब्दः परन्तु स्त्रीलिङ्गे यदा प्रयुज्यते तदा आदिरुदात्तः स्यात्। बलिः तनुः इति उदाहरणद्वयं तत्र पठितं। ततः नव्विषयस्यानिसन्तस्य इति अग्रिमं सूत्रं पठितं। तत्र नप् अर्थात् नपुंसक नाम नपुंसकलिङ्गस्थः यः शब्दः परन्तु अनिसन्तस्य नाम इसन्तः न सः भवति यदा तदा तादृशस्य शब्दस्य प्रकृतसूत्रेण तत्र नाम आद्युदात्तत्वं भवति इति। गतसूत्रेणापि आद्युदात्तत्वमेव यथा आद्युदात्तप्रसङ्गः अयं वर्तते। मध्ये तत्र अपवादाः तु आगमिष्यन्ति एव ते पठिष्यन्ते एव इति एतावान् विषयः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। घृतमिति नव्विषयस्येति प्राप्ते ज्येष्ठ इति उदाहरणे वृद्धशब्दस्य वृद्धस्य च इतीष्ठनीजादेशः युवाल्पयोः कनन्यतरस्याम् इति युवन् शब्दस्य कनादेशः प्रत्युदाहरणे प्रशस्यस्य शः जच इति प्रशस्य शब्दस्य जादेशः अल्पस्य कन् नित्वादिति। तथा च नित्स्वरापवादो यंयोगः पक्षे उदात्तः उदात्त इत्यनुवृत्तेः इति प्रथमः पादः। नव्विषयस्य इसन्तवर्जितस्य नित्यनपुंसकस्य आदिरुदात्तः स्यात् खलु। सर्पिरिति अर्चिशुचि इत्यादिना इसिः इति एवं किल इति एतावत्पर्यन्तः च व्याख्याभागः गते पाठे अस्माभिः पठितः। इमानि एतत् अस्माकं क्रमे फिट्सूत्रप्रकरणस्य अयम् अस्माकं क्रमे फिट्सूत्रप्रकरणस्य द्वितीयः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे फिट्सूत्रप्रकरणस्य अस्य तृतीयः पाठः आरब्धः भवति। द्वितीयः अयं पादः प्रचलति इत्यपि च वयं जानीमः। तत्र अधुना अग्रिमं सूत्रं पठ्यते। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति तृण तावदेव। मूले पश्यामश्चेत् तृणधान्यानां च द्व्यषाम् इत्यस्ति। तृणधान्यानाम् इति तत्र षष्ठीविभक्तेः बहुवचनान्तं भवति पदं। च इति अव्ययपदं भवति। द्व्यषाम् इति
षष्ठीविभक्तेः बहुवचनान्तम् इदं पदं भवति। समीचीनं। तत्र तृणानि च धान्यानि च इतरेतरयोगद्वन्द्वः भवति। तेषां तृणधान्यानां द्व्यषाम् अर्थात् द्वौ अशौ, अश् इति प्राचाम् अच् इत्येतस्य संज्ञा भवति। सम्यक्। द्वौ अशौ येषु ते द्व्यषः, तेषां द्व्यषाम् एवं किल। ततः अथादिः प्राक्शकटेः इत्यतः आदिः इत्यनुवर्तते, भिषोन्तोदात्तः इत्यतः भिषः उदात्तः इति च अनुवर्तते। समीचीनम्। तत्र सूत्रस्य अर्थः द्रष्टव्यः। मूले उक्तं द्व्यचाम् इत्यर्थः, नाम तदेव अश् शब्दः अच् अर्थे प्रयुज्यते। व्याख्याता किं कथयति? तृणवाचिनां धान्यवाचिनां च द्व्यचाम् आदिरुदात्तः स्यात्, अशिति अचः प्राचां संज्ञा, तदुक्तमेव। तदाह द्व्यचाम् इत्यर्थः इति। तर्हि उदाहरणं पश्यामः। तृणवाचिनः उदाहरणमस्ति कुशाः। प्रकृते तदेव प्रकृतसूत्रेण आद्युदात्तता भवति, शेषनिघातः भवति, अनुदात्तं पदमेकवर्जम्। अतः शकारात् परतः विद्यमानः स्वरः तत्र अनुदात्तः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितत्वं च प्राप्नोति। काशाः इत्यस्ति। काश इति शब्दे अपि प्रकृतसूत्रेण केन तृणधान्यानां च द्व्यषाम् इत्यनेन यतः द्व्यच्कः अयमपि शब्दः आद्युदात्तत्वं भवति, शेषनिघातः भवति। अतः प्रकृते पश्चात् शेषनिघातानन्तरम् उदात्तादनुदात्तस्य स्वरितः इति व्यवस्था अपि अवगन्तव्या, द्रष्टव्या। ततः माषाः इति उदाह्रियते। तृणधान्यानां च द्व्यषाम् इत्यनेनैव सूत्रेण प्रकृतेपि नाम तदेव आद्युदात्तता भवति, शेषनिघातादिकं पूर्ववत्। तिलाः अत्रापि पूर्वदेव कार्यं वर्तते, नाम आद्युदात्तत्वं भवति, ततः शेषनिघातादीनि कार्याणि प्रवर्तन्ते इति भावः। सम्यक्। ततः अग्रे बह्वचान्तु गोधूमाः इति। तत्र लघावन्ते द्व्ययश्च बह्वशो गुरुः इत्यनेन मध्योदात्तता भवति। तदेव कथयति व्याख्याता लघावन्ते इति मध्योदात्तता। इदं च सूत्रं पूर्वम् असकृत अस्माभिः श्रुतम्। अस्य पठनं तु अग्रे करिष्यते, पठिष्यते अग्रे इदम्। ततः अग्रिमं सूत्रं पश्यामः। अस्मिन् सूत्रे एतावानेव विशेषः सम्पन्नः। नृः सङ्ख्यायाः किं सूत्रं? नृः सङ्ख्यायाः। व्याख्यातापि इङ्गितं कृतवान्। नृः सङ्ख्या तत्र न च रच नृ, तस्मात् नृः षष्ठीविभक्तेः एकवचनान्तमिदं भवति। सङ्ख्यायाः इत्यपि षष्ठीविभक्तेः एकवचनान्तं भवति। अथादिः प्राक्शकटेः इत्यतः आदिः इत्यनुवर्तते। भिषोन्त उदात्तः इत्यतः भिषः उदात्तः इति च अनुवर्तते। कः सूत्रार्थः? व्याख्यात्रा सूत्रार्थः उच्यमानः अस्ति। किं कथयति? नकाररेफान्तायाः सङ्ख्यायाः आदिरुदात्तः, नाम तादृशी सङ्ख्या, या सङ्ख्या नकारान्ता वर्तते, रेफान्ता च वर्तते, तादृश्याः सङ्ख्यायाः आदिः यः वर्तते सः उदात्तो भवति इति भावः। सम्यक्। उदाहरणानि पश्यामः। तत्र नकारान्तस्य उदाहरणं पञ्च, आद्युदात्तता भवति, शेषनिघातादिकं ततः परं भवति। ततः चत्वारः, रेफान्ता एषा सङ्ख्या वर्तते, अतः अत्र आद्युदात्तता भवति, ततः परम् अन्ये तत्र शेषनिघातादिनियमाः प्रवर्तन्ते।
सम्यक्। पूर्वम् असकृत् श्रुतम् अग्रिमं सूत्रं तदधुना अत्र पठ्यते। व्याख्याता तु चतुष्कपाल इत्यत्र विचारं करोति। चतुष्कपाल इति उदाहरणं तु अग्रे आयास्यति। अग्रे नायास्यति, अत्र पाठभेदः अस्ति। नरः सङ्ख्यायाः इत्यत्र एव पञ्च एतदनन्तरं तत्र मोतिलाल् बनारसीदास् इति पुस्तकस्य इत्यतः प्रकाशिते पुस्तके चत्वारः इत्येव दृश्यते, परन्तु क्वचित् पुस्तकेषु चतुष्कपालः इति पाठः दृश्यते। चतुष्कपालः इति पाठोत्तरं ततः परं क्वचित् पुस्तकेषु कोष्ठकयोः चत्वारः इति पाठः दृश्यते। अतः अस्य व्याख्यातुः पुरतः चतुष्कपाल इति मूले अस्ति नरः सङ्ख्यायाः इति सूत्रे। तत्र कथयति व्याख्याता, किं कथयति? चत्वारः इत्यत्रां स्वरेण भाव्यम्। चतुर् इत्यत्र चतुरश्यसि इति, चतुर्भिरित्यत्र झल्युपोत्तमम् इति, चतुर्णाम् इत्यत्र षट्त्रिचतुर्भ्यः इत्यनेन समासः उदाहृतः। इगन्तकालकपालभगाल इति पूर्वपदप्रकृतिस्वरेण आद्युदात्तोऽयम्। एवं खलु? नाम प्रकृते चतुरपि च कपाल अनयोः समासेन खलु चतुष्कपालः इति सिद्ध्यति। तत्र रेफान्तः वर्तते चतुर्, तस्य प्रकृतिसूत्रेण आद्युदात्तता भवति। एवं खलु? ततः चतुर्कपाल इत्यनयोः समासः जायते, ततः समासस्य इत्यनेन सूत्रेण अन्तोदात्तता प्राप्ता भवति, परन्तु तत्प्रबाध्य इगन्तकालकपालभगाल शरावेषु द्विगो इत्यनेन पूर्वप्रकृतिस्वरः जायते, तेन आद्युदात्तः एव तत्र विशिष्टः भवति। ततः शेषनिघातेन चकारात् परतः अनुदात्तः तु इत्यत्र विद्यमानस्य उकारस्य च स्वरितविधानं भवति, अन्यस्य च अवशिष्टस्य एकश्रुति भवति। सम्यक्, तदेव च व्याख्यात्रा अत्र उक्तं वर्तते। अस्तु, अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति स्वाङ्गशिटां। मूले समग्रं सूत्रं यदि पश्यामः तर्हि सूत्रं दृश्यते, तत्र स्वाङ्गशिटामदन्तानाम् इत्यस्ति। स्वाङ्गशिटाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति। ततः अदन्तानाम्, एवं खलु? एवमेव उक्तं खलु? स्वाङ्गशिटाम् अदन्तानाम् इति षष्ठीविभक्तेः बहुवचनं भवति। स्वाङ्गशिटाम् इति सत्यम् इत्यपि षष्ठीविभक्तेः बहुवचनान्तमेव वर्तते। स्वम् अङ्गं स्वाङ्गं, स्वाङ्गञ्च शिष्टञ्च, स्वाङ्गञ्च शिटश्च, स्वाङ्गशिटः तेषां स्वाङ्गशिटाम्, एवम् अत्र विग्रहः ज्ञेयः। तत्र एवं फिषोन्त उदात्तः इत्यतः फिषः उदात्तः इति च अनुवर्तते। अपि च आदिः कुतः? अथादिः प्राक्शकटेः इत्यतः आदिः इत्येतस्यापि अधिकारः वर्तते इति सूत्रस्य अत्र अर्थः ज्ञातव्यः। षिट् सर्वनाम, मूले उक्तं खलु? षिट् सर्वनाम नाम सर्वनामसंज्ञकः भवति अयं षिट् इति शब्दः। व्याख्याता कथयति स्वाङ्गवाचिनाम् अदन्तानां सर्वनाम्नाम् आदिरुदात्तः स्यात् इति। खलु? स्वाङ्गवाचिनः ते अपेक्ष्यन्ते, अदन्ताः च अपेक्ष्यन्ते, तत्र सर्वनाम्नाम् आदिः यः भवति सः उदात्तः भवति इति उच्यते। न वा? इति अर्थः। स्वम् अङ्गं च स्वाङ्गं भवति, तदपि न विस्मर्तव्यम्। सम्यक्। उदाहरणं पश्यामः। कर्णाभ्यां चुबुकादधि, एवं खलु? कर्णाभ्यां चुबुकात् इत्येव वा? चिबुकात्, कर्णाभ्यां चिबुकात् अधि। शरीरस्य स्वकीयं यत्किमपि अव्ययमत्र भवेत्।
एवं खलु। तर्हि तत्र करणशब्दः चिबुक इति च यः शब्दः वर्तते सः स्वाङ्गवाचकः वर्तते। अपि च स्वाङ्गञ्च शिटश्च, स्वाङ्गवाचकः सर्वनामसंज्ञकः च यः शब्दः, एवं खलु। न तु स्वाङ्गवाचकः सन् सः सर्वनामसंज्ञकोऽपि भवति इति न व्याख्या कर्तव्या। स्वाङ्गवाचकः शब्दः भिन्नः, सर्वशब्दस्य च उदाहरणमत्र भिन्नतया वक्ष्यते, एवं खलु। अतः कर्ण चिबुक इत्यत्र उभयोः अपि प्रकृतसूत्रेण आद्युदात्तता भवति, शेषनिघातः भवति। एवमेव अग्रिमम् उदाहरणं दत्तम्, ओष्ठाविव मधु। सम्यक्। तर्हि ओष्ठ इति शब्दे अपि आद्युदात्तता भवति, ततः तदेव शेषनिघातः स्वरितादिकं यथायथं प्रवर्तते। सर्वनाम्नः उदाहरणं दत्तं, विश्वो विहायाः। तत्र विश्वशब्दः सर्वनामसंज्ञकः वर्तते, अदन्तोऽपि वर्तते, अतः कृत्वा तत्र प्रकृतसूत्रेण आद्युदात्तता भवति, ततः द्वितीयस्य शेषनिघातेन अनुदात्तत्वं भवति इति भावः। इति विशेषः प्रकृते वर्तते। तत्र किमुक्तम्, एषः तु अग्रे उदकमिति इति कथयति व्याख्याता, तत्तु अग्रे आगच्छेत्। एवम् अग्रिमसूत्रस्य प्रत्युदाहरणविचारं कुर्वन्नस्ति व्याख्याता। वयं तु आरम्भात् सूत्रम् आदौ पठामः। तत्र सूत्रं दृश्यते मूले, कथमिति चेत् प्राणिनां कुपूर्वम् इत्यस्ति। प्राणिनां कुपूर्वम् इति, प्राणिनाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति। कुपूर्वम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। कोः पूर्वं कुपूर्वं। सम्यक्। फिषोन्तोदात्तः इत्यतः फिषः उदात्तः इति च अनुवर्तते। आदिः इत्यस्य च अत्र अधिकारः वर्तते। तत्र अथादिः प्राक्शकटेः इत्यतः अनुवृत्तेः। तत्र मूले उक्तं खलु, कवर्गात् पूर्वः आदिरुदात्तः। प्राणिवाचकशब्दे यः कवर्गस्थः यः वर्णः भवति, ततः पूर्वं विद्यमानस्य अचः उदात्तता भवति। यथा काकः इत्यस्ति, वृकः, शुकेषु मे इत्यत्र सर्वत्रापि ककारात् पूर्वं यः कोऽपि अच् दृश्यमानः अस्ति, तस्य अचः तत्र उदात्तता भवति इति। सम्यक्। तत्र काकः इत्यत्र प्रथमककारात् परतः विद्यमानस्य, वृकः इत्यत्र सत्यं, प्रथमककारात् परतः द्वितीयककारात् च पूर्वं विद्यमानस्य काकः इत्यत्र, वृकः इत्यत्र ऋवर्णस्य, शुकः इत्यत्र उवर्णस्य च तत्र उदात्तत्वं भवति, खलु। आदिरुदात्तत्वं भवति। प्राणिनां किं क्षीरं सर्पिर्मधूदकम्, उदकमिति व्याख्याता कथयति। छन्दसि अंगुष्ठोदकबकवशानाम् इत्यन्तोदात्तः। भाषायां तु कर्दमादित्वात् आदिः द्वितीयं चोदात्तम् इति। कर्मादीनां च अग्रे पठिष्यते, एवं खलु। अंगुष्ठोदकबकवशानाम् इति तु पठितम् अस्माभिः सद्यः सूत्रं गते पाठे। इति अत्र भवति विशेषः। अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमं सूत्रं त्यक्तवान्, कथयति। मूले उच्यते खय्युवर्णं कृत्रिमाख्याचेत् खय्युवर्णं कृत्रिमाख्याचेत् इत्यस्ति सूत्रम्। खै इति प्रथमं पदं सप्तम्यन्तं भवति, ततः उवर्णम्
इति प्रथमाविभक्तेः एकवचनान्तं भवति। कृत्रिमाख्या इति प्रथमाविभक्तेः एकवचनान्तं भवति। कृत्रिमस्य आख्या कृत्रिमाख्या। फिषोऽन्त उदात्त इत्यतः फिषः उदात्तः इति च अनुवर्तते। अथादिः प्राक्शकटेः इत्यतः आदिः इति च अनुवर्तते। सूत्रार्थः मूले कृतः वर्तते। किं खै परे वर्णान्तम् उदात्तं स्यात्। यदि तत्र कृत्रिमाख्या नाम कृत्रिमपदार्थस्य विवक्षा अथवा पदार्थः गम्यमानः भवति तदा खै पर्ते परतः आदिभूतः यः उवर्णः तस्य उदात्तः भवति। अथवा खै वर्णात् पूर्वं यः उकारः तस्य उदात्तः भवति इत्येव वक्तव्यं। वस्तुतः आदिः इति अत्र अपेक्षितम् इति प्रायः न स्यात् इति भाति। अस्तु, उदाहरणं कन्दुकः। कन्दुक इत्यत्र उकारात् परतः ककारः वर्तते, स च खै प्रत्याहारे अन्तर्भवति इति कृत्वा प्रकृतसूत्रेण उकारस्य उदात्तता भवति, ततः शेषनिघातः भवति। एवं खलु अनुदात्तत्वम् अन्येषां भवति। उदात्तादनुदात्तस्य स्वरितः इत्यनेन उदात्तात् परतः विद्यमानस्य अनुदात्तस्य स्वरितविधानमपि यथा यथमत्र ज्ञेयम्। सम्यक्। ततः अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। उनर्वन् मूले पश्यामश्चेत् उनर्वन्नन्तानाम् इति भवति सूत्रम्। तत्र सूत्रस्य पदच्छेदो द्रष्टव्यः। उनर्वन्तानाम् इति एकमेव पदं भवति। उनर्वन्नन्तानाम् एवं खलु षष्ठीविभक्तेः बहुवचनान्तं भवति। उनश्च आच अर्थात् ऋ, उनश्च ऋ च वञ्च उनर्वनः मध्यगुणः भवति। ते अन्ते येषान्ते उनर्वन्ताः तेषाम् उनर्वन्तानाम् इतरेतरयोगद्वन्द्वगर्भबहुव्रीहि समासः प्रकृते भवति। भिषोऽन्त उदात्तः इत्यतः उदात्तः फिषः इति च अनुवर्तते। अपि च अथादिः प्राक्शकटेः इत्यस्य अधिकारः अयं वर्तते। व्याख्याता कथयति उन ऋ वन् एतदन्तानाम् आदिरुदात्तः स्यात्। एवं खलु तत्र उन इत्यस्य उदाहरणमुच्यमानमस्ति इति भावः। वरुणवो वरुणवो ऋषादसम् इति अस्ति। प्रकृते वरुण इति शब्दः उन इति प्रत्ययान्तः वर्तते। उन्नान्तत्वम् अस्य वर्तते। अतः उनर्वन्नन्तानाम् इत्यनेन सूत्रेण किम् उक्तम्? आद्युदात्तता इति खलु। अतः वरुण इत्यत्र वकारात् परतः यः अकारः तस्य उदात्तविधानं भवति। ततः अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः इति वा द्रष्टव्यं यथा यथम्। ऋवर्णस्य उदाहरणमुच्यते। किं मूले ऋ अर्थात् उदाहरणमुच्यते इति शेषः। स्वसारं त्वाकृणवै स्वसृशब्दः वर्तते। अतः प्रकृते स्व इत्यत्र यः वर्तते आदिः अच्च तस्य प्रकृतसूत्रेण उदात्तता भवति। ततः शेषनिघातः ततः उदात्तादनुदात्तस्य स्वरितः इति च विधानं द्रष्टव्यम्। वन् अर्थात् वन्नन्तस्य उदाहरणमुच्यते। पीवानं मेषम्। पीवन् इति शब्दः भवति। पीवानम् इति द्वितीयाविभक्तेः एकवचनान्तं भवति। अतः प्रकृतसूत्रेण आद्युदात्तता भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जं ततः स्वरितः अर्थात् उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं चापि भवति इति भावः। समीचीनम्। ततः अग्रे व्याख्याता कथयति ह्रस्वान्तस्य तत्तु इतोपि अग्रिमं सूत्रमस्ति। अग्रिमं सूत्रं त्यक्तवान् अस्ति, तद् वयं पठामः। मूले सूत्रं दृश्यते वर्णानां तणतिनिदान्तानाम् इति भवति सूत्रम्।
सम्यक्। तत्र वर्णानाम् इति षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। तणतिनितान्तानाम् इति अपि षष्ठीविभक्तेः बहुवचनान्तं भवति। तश्च अणश्च तिश्च निश्च तच तणतिनितः तणतिनितः अन्ते येषान्ते तणतिनितान्तः तेषां तणतिनितान्तानाम् इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिः वर्तते। भिषोन्तोदात्तः इत्यतः अन्तः इत्यनुवर्तते। क्षन्तव्यः, भिषः उदात्तः इति अनुवर्तते। अथादिः प्राक्-शकटेः इति च अधिक्रियते। कः अर्थः? मूले उक्तम्। आदिरुदात्तः अर्थात् वर्णवाचकाः ये शब्दाः वर्तन्ते ते यदि तान्ताः णान्ताः त्यन्ताः ण्यन्ताः तान्ताः नाम त् अन्ताः भवन्ति तदा तादृशानां प्रातिपदिकानाम् आद्यः अच् उदात्तः भवति इति भावः इत्यस्ति। खलु उदाहरणं पश्यामः। एतः हरिणः त अन्ते यस्य भवति तादृशम् उदाहरणम् एतः। सम्यक्। अयं तान्तः वर्तते। सम्यक्। अतः प्रकृतसूत्रेण आद्युदात्तविधानं भवति। शेषनिघातः स्वरितः चापि अवगन्तव्यः यथायथम्। हरिणः अयणान्तः वर्तते। अत्रापि आद्युदात्तता भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जम् इत्यादिकं द्रष्टव्यम्। उदात्तादनुदात्तस्य स्वरितः ततः ण इत्यस्य प्रचयः अपि अत्र भवति। एकश्रुतिः इत्यर्थः। त्यन्तस्य उदाहरणम् अस्ति मूले उक्तं शितिः। प्रकृतसूत्रेण आद्युदात्तता भवति। ततः शेषनिघातः अनुदात्तः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं चापि द्रष्टव्यम्। ण्यन्तस्य उदाहरणं पृश्निः एवं खलु। एते सर्वेपि वर्णवाचकाः। शितिः इति नीलवर्णवाचकः वर्तते। हरिणः इत्यपि वर्णवाचकः एव अस्ति। एतः इति श्वेतवर्णवाचकः भवति। हरिणः इति किं वर्णवाचकः इति द्रष्टव्यम्। पृश्निः इति शुक्लवर्णवाचकः एव भवति। अतः पृश्नि इति शब्दस्य प्रकृतसूत्रेण तत्र आद्युदात्तता भवति। ततः शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इति च स्वरितविधानम्। तन्तः शब्दः त अन्ते यस्य सः तन्तः कः? हरित् इति अस्ति। तान्तः भिन्नः तन्तः भिन्नः एवं खलु। अतः प्रकृतसूत्रेणैव वर्णानां तणतिनितान्तानाम् इत्यनेन सूत्रेण आद्युदात्तता भवति। हकारात् परतः विद्यमानः अकारः उदात्तः। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन अनुदात्तता। ततः स्वरितत्वं नाम ततः परतः विद्यमानस्य स्वरस्य अनुदात्तता। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं द्रष्टव्यम्। तणतिनितान्तानाम् अस्तु सम्पन्नम्। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। ह्रस्वान्तस्य मूले सूत्रं पश्यामश्चेत् सूत्रं भवति ह्रस्वान्तस्य ह्रस्वमनृतताच्छील्ये इति। ह्रस्वान्तस्य इति षष्ठीविभक्तेः एकवचनान्तं भवति। ततः ह्रस्वम् इति प्रथमविभक्तेः एकवचनान्तं भवति। अनृत् इति अपि प्रथमविभक्तेः एकवचनान्तं भवति। ताच्छील्ये इति सप्तमी विभक्तेः एकवचनान्तं भवति। भिषोन्तोदात्तः इत्यतः भिषः उदात्तः इति अनुवर्तते। अथादिः प्राक्-शकटेः इति च अधिक्रियते। सूत्रार्थं पश्यामः। व्याख्याता कथयति। व्याख्याता तु तत्र दलकृत्यमेव बोधयन् अस्ति। भवतु नाम तत्र सूत्रार्थं पश्यामः। ऋद्वर्ज्यं ह्रस्वान्तस्य आदिभूतं
ह्रस्वम् उदात्तं स्यात् इति। अनृत् एतस्मात् अयमर्थः लभ्यते। ऋद्वर्ज्यं ह्रस्वान्तस्य आदिभूतं सम्यक् ह्रस्वान्तं भवेत् परन्तु आदिभूतमपि ह्रस्वमेव स्यात् परन्तु ऋद्वर्ज्यं स्यात् ऋकारभिन्नं स्यात् तस्य उदात्तं भवति। मुनि इति शब्दे भवन्तः द्रष्टुं शक्नुवन्ति ह्रस्वान्तः अयं शब्दः अस्य आदिः यः अस्ति सः ऋद्वर्ज्यः उकारः वर्तते अतः तस्य उदात्तता भवति। ततः शेषनिघातः अनुदात्तता भवति। ततः उदात्तात् अनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानञ्च भवति इति भावः। समीचीनं। दलकृत्यं मूलेन उक्तं व्याख्याता कथयन्नस्ति अनृतकं नृशंसः। सम्यक् ह्रस्वान्तः परन्तु आद्यः अत्र स्वरः यः अस्ति सः ऋवर्णः वर्तते। ह्रस्वः अस्ति परन्तु ऋवर्णः अस्ति अतः प्रकृते आद्युदात्तता न भवति इति भावः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। अक्षस्य मूले पश्यामश्चेत् सूत्रं भवति अक्षस्यादेवनस्य इति अस्ति सूत्रम्। अक्षस्य इति षष्ठीविभक्तेः एकवचनान्तं भवति। अदेवनस्य इत्यपि षष्ठीविभक्तेः एकवचनान्तं भवति। न देवनम् अदेवनं तस्य अदेवनस्य फिषोन्तोदात्तः इत्यतः फिषः उदात्तः इति अनुवर्तते। अथादिः प्राक्शकटेः इत्यस्य च अधिकारः प्रकृते वर्तते। शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। आद्युदात्तः व्याख्याता कथयति अदेवनस्य अक्षस्य आदिरुदात्तः अदेवनार्थे प्रयुक्तः यः अदेवनं नाम अद्यूतं नाम द्यूतार्थेन प्रयुज्यते यः अक्षशब्दः तादृशस्य आदिरुदात्तः भवति। आदिः अच उदात्तः भवति इति भावः। सम्यक्। तत्र तस्य नाक्षः इति अस्ति मूले। तर्हि प्रकृते आद्युदात्तता भवति। ततः शेषनिघातः ततः तस्य स्वरितत्वविधानं। समीचीनं। दलकृत्यम् उक्तं देवने तु अक्षैर्मादिव्यः इति खलु। अतः प्रकृते अक्षैर्मादिव्यः इत्यत्र नाम देवनार्थः अस्ति इति कृत्वा आद्युदात्तता न भवति इति भावः। अतः प्रकृते भिषोन्तोदात्तेन अन्तोदात्तता भवति। ततः शेषनिघातः भवति। एवं खलु। वेदस्य उपदेशः अक्षैर्मादिव्यः नाम द्यूतक्रीडा न कर्तव्या अन्यथा महाभारतमेव भवति अधर्मः सः। यः दोषवशात् युधिष्ठिरादिभिः कृतः पश्चात् तस्य दुष्परिणामः अपि अनुभूतः। यद्यपि युधिष्ठिरः धर्मराजः पश्चात् धर्ममार्गे एव प्रवृत्तः परन्तु प्रारब्धकर्मानुसारं कदाचित् बुद्ध्याः विवेकः अपगच्छति। अस्तु। अग्रिमसूत्रं प्रति इङ्गितं करोति व्याख्याता। अर्धस्य इति कथयति। सूत्रम् अस्ति मूले अर्धस्य समद्योतने। अपि च इतः अपि गतसूत्रादपि गतसूत्रे ताच्छील्यार्थः स्पष्टः अस्ति खलु तत्स्वभावता इत्यर्थः। अस्तु। प्रायः मया नोक्तम् अधुना स्मार्यते। भवतु नाम सूत्रमस्ति अर्धस्य समद्योतने। तत्र अर्धस्य इति षष्ठीविभक्तेः एकवचनान्तं भवति। असमद्योतने इति सप्तमीविभक्तेः एकवचनान्तं भवति। समस्य द्योतनं समद्योतनं न समद्योतनं असमद्योतनं तस्मिन् असमद्योतने। एवं खलु। तत्र षष्ठीतत्पुरुषगर्भः नञ्तत्पुरुषः भवति। भिषोन्तोदात्तः इत्यतः पिषः उदात्तः इति अनुवर्तते।
अथादिः प्राक् शकटेः इत्यस्य च अयम् अधिकारः भवति। व्याख्याता सूत्रार्थं कुर्वन्नस्ति। पश्यन्तु, असमद्योतने अर्धशब्दस्य आदिः उदात्तः भवति इति। एवं खलु? तत्र समानभागः समानांशः इति अर्थः विवक्षितः समद्योतनम् इत्यनेन। तादृशः अर्थः यदि विवक्षितः न भवति तादृशस्य अर्थशब्दस्य आद्यः अच् उदात्तः भवति। अर्धो ग्रामस्य इत्यत्र आद्युदात्तता भवति। समेंशके तु अर्धं पिप्पल्याः, तत्र तु अन्तोदात्तता एव भवति, शेषनिघातः भवति। सम्यक् इति अस्ति विशेषः। व्याख्याता किं कथयति? व्याख्याता तु अग्रे एव गतः। अग्रिमं सूत्रं वयं पश्यामः। सूत्रं भवति तत्र पाठः नष्टः अस्ति। पीतद्रवर्थानां, तत्र द्र अस्ति, तत् पीतद्रवर्थानां, अतः तत् सम्यक् कर्तव्यम्। तत्र पीतद्रवर्थानाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति। फिषोन्त उदात्तः इत्यतः अन्तः फिषः उदात्तः इति अनुवर्तते। अथादिः प्राक् शकटेः इति च अधिकारः भवति। तत्र विग्रहः ज्ञेयः। पितद्रुः अर्थः येषान्ते पितद्रवर्थः तेषां पृतद्वर्थानां बहुव्रीहि समासो भवति। तर्हि क्षन्तव्य पित इति नास्ति, पीतद्रवर्थानां प्रातिपदिकानां यः आद्यः च सः उदात्तः भवति इति अर्थः भवति। पीतद्रुः सरलः वृक्षविशेषस्य इदं नाम भवति। सरलः, पूतिकाष्ठः, द्रुमोत्पल इत्यादयः तस्य पर्यायशब्दाः भवन्ति। अतः सरलः इति तस्य पर्यायशब्दः एव द्रष्टव्यः। अतः तस्य आद्युदात्तता भवति। पीतद्रुशब्दस्यापि आद्युदात्तता भवति, ततः शेषनिघातादिकम् अत्र द्रष्टव्यम्। अनुदात्तं पदमेकवर्जं स्वरितस्य उदात्तादनुदात्तस्य स्वरितः इत्यादिः यथा यथं प्राप्तं यदि तत् परिगणनीयम्, अवधेयम्। एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पठामः। व्याख्यायामपि पठ्यमानमस्ति अग्रिमं सूत्रं। ग्रामादीनाञ्च, ग्रामादीनां षष्ठीविभक्तेः बहुवचनान्तं च इति अव्ययपदं भवति। फिषोन्त उदात्तः इत्यतः फिषः उदात्तः इति अनुवर्तते। अथादिः प्राक् शकटेः इति च अधिकारः सम्बध्यते। सूत्रार्थः नोक्तः। व्याख्यात्रा शेषपूर्णेन सूत्रार्थः उक्तः। आदिरुदात्तः, अयं कश्चन गणः क्रियते। ग्रामादिगणे पठितेभ्यः शब्देभ्यः पठितानां शब्दानां यः आदिः अच् सः उदात्तः भवति इति अर्थः। तत्र उदाह्रियन्ते ग्रामः, सोमः, यामः, सर्वत्र आदिरुदात्तता भवति। ततः परिशेषात् नाम शेषनिघातः भवति। अनुदात्तं पदमेकवर्जं, ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं चापि भवति इति भावः। सम्यक्। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। लुबन्तस्य मूले पश्यामश्चेत् सूत्रं भवति लुबन्तस्योपमेयनामधेयस्य इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। लुबन्तस्य षष्ठीविभक्तेः एकवचनान्तम्, उपमेयनामधेयस्य इत्यपि षष्ठीविभक्तेः एकवचनान्तं भवति। लुप् अन्ते यस्य सः लुबन्तः, तस्य लुबन्तस्य। उपमेयश्च असौ नामधेयश्च उपमेयनामधेयः तस्य उपमेयनामधेयस्य कर्मधारयः च अत्र अवगन्तव्यः। फिषोन्त उदात्तः इत्यतः फिषः उदात्तः। अथादिः प्राक् शकटेः इति च अधिकारः अत्र सम्बध्यते। सूत्रार्थः व्याख्यात्रा उच्यमानः अस्ति। उपमेयवाचिनः लुबन्तस्य आदिरुदात्तः। एवं खलु? उपमेयवाची यः लुबन्तः शब्दः वर्तते तस्य यः आदिः सः उदात्तः
भवति। उपमेयवाचकः उपमेयवाची सः अपेक्षितः, पुनः लुबन्तः च अपेक्षितः। सम्यक् उदाह्रियते। चञ्चा इव चञ्चा। पूर्वमपि इदम् उदाहरणमागतमासीत्। कथयति इवे प्रतिकृतौ इति विहितस्य, नाम चञ्चाशब्दात् इवे प्रतिकृतौ इत्यनेन कन् विधीयते। लुम् मनुष्य इति कनो लुप्, लुम् मनुष्ये इति कनो लुप्, कनः लुप् भवति। लुबन्तस्य अस्तु, अग्रे प्रत्युदाहरणमस्ति। लुप् भवति, अतः चञ्चा इत्येतस्य आद्युदात्तता भवति शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इति च। अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः इति च भवति इति भावः। सम्यक्। स्फिगन्तस्येति पाठान्तरम्। स्फिगिति लुपः प्राचां संज्ञा। एवं खलु क्वचित् लुबन्तस्य इत्यपेक्षया उपमेयनामधेयस्य। अतः तथा चेदपि अर्थः समानः एव, यतः स्फिग् इति लुपः एव संज्ञा भवति प्राचाम् आचार्याणाम् इति भावः। एवं खलु इति विशेषः। व्याख्याता दलकृत्यं प्रस्तौति। किं कथयति? लुबन्तस्य किम् अग्निर्माणवकः। अयन् अग्निशब्दः लुबन्तकः नास्ति इति कृत्वा प्रकृते अयम् आद्युदात्तः न प्रवर्तते इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। न वृक्षा, मूले पश्यामश्चेत् सूत्रं भवति न वृक्षपर्वतविशेषव्याघ्रसिंहमहिषाणाम् इत्यस्ति। न इति अव्ययपदं भवति। वृक्षपर्वतविशेषव्याघ्रसिंहमहिषाणाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति। वृक्षश्च पर्वतश्च वृक्षपर्वतौ तयोः वृक्षपर्वतौ तौ च विशेषौ च वृक्षपर्वतविशेषौ। सम्यक् सम्यक्। वृक्षपर्वतविशेषौ च व्याघ्रश्च सिंहश्च महिषश्च। वृक्षपर्वतविशेषव्याघ्रसिंहमहिषाः तेषां वृक्षपर्वतविशेषव्याघ्रसिंहमहिषाणाम् एवमत्र विग्रहः कर्तव्यः। लुबन्तस्य उपमेयनामधेयस्य इति अनुवर्तते। अथादिः प्राक् शकटेः इति अधिकारः अत्र सम्बध्यते। भिषोन्तोदात्तः इत्यतः भिषः उदात्तः इति च अनुवर्तते। तत्र मूले कथयति किम्? येषाम् उपमेयनाम्नाम् आदुर्दात्तः न निषेधः क्रियते। एवं खलु गतसूत्रेण यः आदुर्दात्तः प्राप्तः अथवा भिषो नैव गतसूत्रेणैव खलु सः न भवति। वस्तुतः गतसूत्रेण तु निषेधः कृतः खलु। अयमपि निषेधः एव अस्ति। तर्हि गतसूत्रात् तत्र गतसूत्रे किमुक्तं? लुबन्तस्य उपमेयनामधेयस्य गतसूत्रेण निषेधः न कृतः, विधानमेव कृतं। सत्यं सत्यम्। अतः प्रकृते या आद्युदात्तता प्राप्ता तस्याः निषेधः क्रियते इति भावः। तर्हि उदाहरणानि पश्यामः। व्याख्याता कथयति पूर्वेण प्राप्तम् आद्युदात्तत्वं निषिध्यते। अत्र वृक्षपर्वतविशेषग्रहान् वृक्ष इवयं वृक्षः। ग्रहणात् इति स्यात् वा इति पाठभेदः द्रष्टव्यः। अत्र वृक्षपर्वतविशेषग्रहणात् वृक्षः इवायं वृक्षः पर्वतः। अत्र पूर्वेण आद्युदात्तत्वं भवत्येव। एवं किल? आम्। परन्तु मूले उदाहरणं दृश्यते। ताल इव तालः। नाम तालवृक्षसमानः वृक्षः तालः इत्युच्यते। तालः न, परन्तु तद्वत् तत्समानतया वर्तते अयं वृक्षः इति। सम्यक्। तर्हि प्रकृते तद् इवे प्रतिकृतौ इत्यनेन ताल इव इति विग्रहे तालशब्दात् तद् संज्ञायां कन् इवे प्रतिकृतौ इति प्रसङ्गे संज्ञायां कन् इत्यनेन कन् भवति।
देववधादिभ्यश्चित्तेन तस्य लुप् भवति, ताल इत्येव अवशिष्यते। ततः लुबन्तः अयं शब्दः अस्माकं सविधे लभ्यते। नामधेयभूतोऽपि वर्तते। अतः उपमेयनामधेयस्य इत्यनेन सूत्रेण आद्युदात्तत्वं प्राप्तं भवति। परन्तु प्रकृतसूत्रेण केन न वृक्षपर्वतविशेषव्याघ्रसिंहमहिषाणाम् इत्यनेन निषेधः भवति। ततः भिषोन्त उदात्तः इत्यनेन अन्तोदात्तता एव भवति। अतः ताल इत्यत्र लकारात् परतः विद्यमानः यः आकारः तस्य उदात्तता भवति। ततः शेषनिघातः भवति, अर्थात् अनुदात्तं पदमेकवर्जम् इत्यस्य प्रवृत्तिः भवति इति भावः। मेरुरिव मेरुः, अत्रापि तथैव अस्ति। प्राक्तनसूत्रेण प्रकृते अपि आद्युदात्तता प्राप्ता भवति, परन्तु प्रकृतसूत्रेण निषेधः भवति। भिषोन्तोदात्तः इत्यनेन उदात्तविधानमेव भवति। एवं खलु। तत्र व्याख्यात्र किमुक्तं पुनः पठामः एकवारम्। अत्र वृक्षपर्वतविशेषग्रहणात् त इत्येव स्यात्, ग्रहणान् इति न स्यात् प्रायः। ग्रहणाद् वृक्षः इव अयं वृक्षः पर्वतः, एवं खलु। वृक्षः इव अयं वृक्षः पूर्णविरामः, ततः पर्वतः इत्यपि तथैव साध्यते इति। अत्र पूर्वेण आद्युदात्तत्वं भवत्येव इत्युक्तम्। अस्तु, ततः व्याघ्रः इत्यपि अस्ति खलु। नाम व्याघ्र इव व्याघ्रः, सिंह इव सिंहः, महिष इव महिषः। यथा तादृशः अर्थः स्वीकृतः एव यत्र न उपमेयार्थः लभ्येत। अन्यथा लुबन्तस्योपमेयनामधेयस्य इत्यस्य प्रवर्तनं न स्यात्, तस्य प्रवृत्तिः अत्र प्रदर्शनीया। ततः परमेव प्रकृतसूत्रेण अत्र निषेधः वक्तुं शक्यः इति भावः। सम्यक् इत्यस्ति विशेषः। अग्रिमसूत्रं प्रति गच्छामः। व्याख्याता इङ्गितं करोति। राजविशेषस्य मूलसूत्रं पठामः चेत् राजविशेषस्य यमन् वाचेत् इत्यस्ति। राजा च असौ विशेषश्च राजविशेषः, तस्य राजविशेषस्य षष्ठीविभक्तेः एकवचनान्तमिदं भवति। यमन् वा इति प्रथमाविभक्तेः एकवचनान्तं भवति। चेत् इति अव्ययं भवति। अथादिः प्राक्षकटेः इति अधिकारः अत्र सम्बध्यते। भिषोन्तोदात्तः इत्यतः भिषः उदात्तः इति च लभ्यते। लुबन्तस्य उपमेयनामधेयस्य इति चापि अत्र सम्बध्यते। सम्यक्। कः अर्थः व्याख्याता कथयति पश्यन्तु। लुबन्तस्य उपमेयनामधेयस्य राजविशेषस्य आद्युदात्तः यमन्वाचेन्नामधेयं भवति। कः नाम किं नाम अपेक्षितं? यमन्वा। पूर्वेणैव सिद्धे नियमार्थमिदं। कः नियमः? राजविशेषस्य चेत् वृद्धस्य एव इत्याहुः। फिड्वृत्तौ तु वृद्धस्य चेत् राजविशेषस्येवेति नियमो दर्शितः, एवं खलु। अस्तु, तत्र मूले पश्यामः। उदाहरणं यमन् वा वृद्धः, एवं खलु। अर्थः स्पष्टः किल व्याख्यात्रा यदुक्तं। लुबन्तस्य उपमेयनामधेयस्य राजविशेषस्य आद्युदात्तः इति। तर्हि यमन् वा इति वर्तते। यमन् वा वृद्धः, वस्तुतः इदम् उदाहरणं नास्ति, आङ्ग इति उदाहरणमस्ति। अर्थात् अत्र किम् उच्यते नाम यमन्वाचेन्नामधेयं भवति। ओहो, एषः तु एवं कथयति व्याख्याता, तथा कथं? नामधेयं यमन् वा भवेत्, नाम वृद्धसंज्ञकः भवेत् इति भावः। प्राचामाचार्याणां मते वृद्धसंज्ञायाः नाम भवति यमन् वा इति। उदाहरणं तु प्रकृते आङ्ग इति अस्ति, अतः अत्र भ्रमं मा प्राप्नुवन्तु। अस्माभिः उच्यते खलु तत्र वृद्धिर्यस्याचामादिस्तद्वृद्धं, तद्वृद्धं प्रकृते यमन् वा इति नाम्ना उच्यते, एवं खलु। राजविशेषस्य यमन् वा चेत् नाम यमन् वा नाम वृद्धसंज्ञकः सः भवति यदि, तर्हि सम्यक्। उदाहरणं तु आङ्गः इति वर्तते, एवं किल। अङ्ग इव
अयम् आङ्गः सम्यक्। तर्हि प्रकृते अङ्ग इव इत्येतस्मिन् अर्थे अण नैव तदा आङ्गशब्दः अत्र मूलतः भवति अङ्गस्य इदम् अथवा अङ्गस्य अपत्यम् इत्यादिषु अर्थेषु अथवा तद्राजसंज्ञकः प्रत्ययः आङ्ग इति साध्यते। आङ्ग इव अयम् इति विग्रहे इवे प्रतिकृतौ इत्यादिभिः कन् इति प्रत्ययः भवति। खलु तस्य लुम् मनुष्य इत्यनेन लुब् भवति। तस्य प्रकृतसूत्रेण नाम आङ्ग इति यद्भवति तस्य राजविशेषस्य यमन्वा चेत् आङ्ग इति वृद्धसंज्ञकोऽपि वर्तते नाम यमन्वा अस्ति एव। अतः प्रकृतसूत्रेण तस्य आद्युदात्तता भवति एवं खलु। अतः आङ्ग इत्यत्र आ यः वर्तते तस्य उदात्तत्वं भवति। ततः शेषनिघातद्वारा अवशिष्टस्य स्वरस्य अनुदात्तत्वं प्रकृते भवति इति भावः। समीचीनम्। अग्रे कथयति अङ्गाः प्रत्युदाहरणम्। अङ्गाः इति प्रत्युदाहरणं भवति नाम वचनस्थं नाम अस्य वृद्धत्वं नास्ति, वृद्धसंज्ञा अत्र नास्ति एवं खलु। राजविशेषवाचकः शब्दः अयमपि अस्ति एव, परन्तु यमन्वा नास्ति एषः नाम वृद्धसंज्ञकः नास्ति इति कृत्वा प्रकृतसूत्रेण आद्युदात्तता अपि न भवति इति भावः। समीचीनम्। इत्यस्ति अत्र विशेषः। अधुना अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। लघावन्ते मूले सूत्रं दृश्यते। लघावन्ते द्वयोश्च बह्वशो गुरुः। अशिति प्राचाम् अचः संज्ञा वर्तते इति च वयं जानीमः। सूत्रस्य पदच्छेदं पश्यामः। लघौ इति सप्तमी विभक्तेः एकवचनान्तं भवति। अन्ते इत्यपि सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। द्वयोः इति षष्ठी विभक्तेः द्विवचनान्तं भवति। च इति अव्ययपदं भवति। बह्वशः इति षष्ठी विभक्तेः एकवचनान्तं भवति। गुरुः इति प्रथमाविभक्तेः एकवचनान्तं भवति। बहवः अशः यस्मिन् सः बह्वश तस्य बह्वशः एवं खलु। प्रकृते तदेव फिषोऽन्त उदात्तः इति सूत्रात् फिषः उदात्तः इति च अनुवर्तते। अथादिः प्राक्शकटेः इति च अत्र तस्य नाम आदित्वम् अत्र न सम्बध्यते, यतः आदेः अत्र स्वरविधानं न भवति इति भावः। सूत्रार्थः उच्यमानः वर्तते। मूले पश्यन्तु। अन्ते लघौ। अन्ते लघौ नाम अन्ते लघुवर्णः भवेत्। लघु कः भवति इति वयं जानीमः। अग्रे पश्यन्तु। द्वयोश्च लघ्वोः सतोः अन्ते एकम् अक्षरं लघुसंज्ञकं भवेत् अथवा तत्र अक्षरद्वयं लघु भवेत्। द्वयोश्च लघ्वोः सतोः बह्वचकस्य गुरुः उदात्तः स्यात्। नाम द्वयोः सतोः लघुः अथवा अवरतः तत्र लघुस्वरद्वयं भवेत्। तादृशस्य अनेकाचकस्य अथवा बह्वचकस्य प्रातिपदिकस्य यः गुरुसंज्ञकः भवति स्वरः, तस्य गुरुसंज्ञकस्य स्वरस्य गुरुसंज्ञकः यः अच् तस्य उदात्तता भवति इति भावः, इति सूत्रस्य अर्थो भवति। सम्यक्। अर्थः अत्र दृष्टः अस्माभिः। उदाहरणविषये चर्चां वयम् अग्रिमे पाठे करिष्यामः। व्याख्याता च अत्र कान् विचारान् उपस्थापयन् अस्ति तच्चापि वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च
फिटसूत्रप्रकरणस्यास्य अस्माकं क्रमे एषः तृतीयः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।